त्रिशाकै बिल्वपत्रैश्च अस्चिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् कोटिकन्या महादानं किल पर्वतकोटयः काञ्चनं सर्वदानेन एकबिल्वं शिवार्पणम् क्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं कृत्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं कृत्वा निराहारो महेश्वराः नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकानि च दानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रं च आयुधं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेशं वाहनमेव च बिल्वमेव सर्वाङ्गम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणम्